ओम मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम पुंडरीकाक्ष मंगलायतनो हरि सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणे नमोस्तुते आचम्याम् ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः हस्तौ प्रक्षालनम् गोविन्दाय नमो नमः ओम यपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यः स्मरेत् पुण्डरीकाक्षम् स वा याभ्यन्तरः सुधि ओम पुण्डरीकाक्ष पुनादो पुण्डरीकाक्ष पुनादो पुनादु पुण्डरीकाक्षः स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टानेमिः स्वस्ति नो बृहस्पतिर्दधातु द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधिजतो यतः समीहसे ततो नो अभयं गुरु सन्नः गुरुप्रजाभ्यो भयं नः पशुभ्यः सुशान्तिर्भवतु श्रीमन्महागणाधिपतये नमः विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवम् वन्दे काशीं गुहां गंगां भवानी मणिकर्णिकां वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा विनायकं गुरुं भानुर्ब्रह्म विष्णुर्महेश्वरान् सरस्वती प्रणम्यादौ सर्वकामार्थसिद्धये धर्मकामार्थसिद्धये सिद्धिबुद्धिसहिताय स्वस्ति श्रीमन्महागणाधिपतये नमः संकल्पः हस्ते जलाक्षतभुजपाणिं गृहीत्वा संकल्पं स्मरेयुः ओम तिथि विष्णुस्तथा वारं नक्षत्रं विष्णुरेव च योगस्याकरणं चैव सर्वं विष्णुमयं जगत् ओम विष्णुरविष्णुरविष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञाः प्रवर्धमानस्याद्य श्रीब्राह्मणोऽनिये द्वितीयप्रारथे श्रीश्वेतवाराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे युगे कलियुगे कलिप्रथमचरणे जम्बुद्वीपे भरतखण्डे भारतवर्षे आर्याव्रते कदेशान्तर्गते अविमुक्तवाराणसी क्षेत्रे आनन्दवने महाश्मशाने गौरीमुखे त्रिकण्टकविराजिते भागीरथ्याः उत्तरवाहिन्याः पश्चिमे दिग्भागे प्रभवादिषष्टि संवत्सराणां मध्ये पिङ्गलनामाब्द संवत्सरे श्रीसूर्ये सौम्यायणीयाम्यगूलः ग्रीष्मऋतौ मासानां मासोत्तमे मासे महामाङ्गल्यप्रदमासे शुभे ज्येष्ठमासे शुक्ले पक्षे शुक्लपक्षीया अद्य द्वादश्यायां महापर्वणपुण्यतिथौ भौमवासराणवितायां शुभनक्षत्रे शुभयोगे शुभकरणे शुभचन्द्रे शुभसूर्ये शेषे सुग्रहेषु यथा यथा राशिस्थान स्थितेषु सत्सु एवं ग्रह गुणगणविशेषणविशिष्टायां वेलायां शुभपुण्यतिथौ गोत्रनामः समस्तदेशवासिनां
प्रतिनिधिभूतोऽहम् आत्मनः श्रुतिस्मृतिपुराणोक्त वेदोक्तशास्त्रोक्त पुण्यफल्यप्राप्त्यर्थम् शरीरे आरोग्यता प्राप्त्यर्थम् सर्वत्र यश विजय कीर्तिलाभादि प्राप्त्यर्थम् विशेषतः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मां कश्चित् दुःखभाग् भवेत् इति कामनयाः श्रीगङ्गादेवी सुप्रसन्नार्थं च अद्य बहुभिः ब्राह्मणैः सह मातेश्वरी गङ्गादेवी पूजनम् अहं करिष्ये। तत्रादौ निर्विघ्नतासनसिद्ध्यर्थम् आदौ गणेशम्बिकयोः स्मरणं च करिष्ये। ॐ मङ्गलानां द्वा गणपतिगुं हवामहे प्रियाणां द्वा प्रियपतिगुं हवामहे निधीनां द्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भदम त्वमजासि गर्भदम् अम्बे अम्बिके बालिके नमानयति कश्चन षष्ठ्य स्वगः सुभद्रिकाम् कम्बेलवासिनीम् ध्यानं समर्पयामि श्रीगणेशाम्बिकाभ्यां नमः। मातेश्वरी गङ्गादेवी पूजनम् अथ ध्यानम्। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै निहता प्रणता स्मताम् ध्यानं समर्पयामि मातेश्वरी गङ्गादेव्यै नमः। एतानि पाद्यम् अर्घ्यं मुखे आत्मनीयं सर्वाङ्गे स्नानीयं जलम् समर्पयामि यथ पयस्नानम्। ॐ पयः पृथिव्यां पयवो खदे घुपय दिव्यन्तरिक्षे पयोधाः पयस्वदेः प्रदिशः सन्तु मह्यम्। पयस्नानं समर्पयामि मातेश्वरी गङ्गादेव्यै नमः। पयस्नानान्ते शुद्ध्योदकस्नानम्। ॐ देवस्य त्वा सविदुः प्रसवे स्विनोत् बाहुभ्यां पूष्णो हस्ताभ्याम् शुद्ध्योदकस्नानीयं जलं समर्पयामि मातेश्वरी गङ्गादेव्यै नमः। गन्धाक्षतपुष्पाणि ॐ गन्धद्वारां दुराधर्षां नित्यपुष्टां गणेशणीम् ईश्वरीं सर्वभूतानां दामिहो बभ्वये श्रियाम् अक्षण्णमीमदन्तसवप्रिया अधूखदा स्तोखद स्वभानवो विप्राणविष्ठयामदि जोजान्विन्द्रदे हरे ओखदेः प्रतिमोदध्वं पुक्पवदेः प्रसूवरेः अथवा इव सजिद्वरेर्पेरुधा पारैष्वः काण्डात् काण्डात् प्ररोहन्ति परुघः परुघस्परि एवानो दुर्भे व्रदनु सहद्रेण सदेन च नमो विल्मिने जगवजिने च नमो बर्मिने च बरुधिने च नमः। श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च इदं विस्तुर्विजग्रमेत्रे धानि दधे पदम् समूढमसि अपाग्मुसूरे स्वाहा। गन्धाक्षतपुष्पाणिं दुर्वाङ्कुराणि बिल्वपत्राणि तुलसीदलानिं समर्पयामि मातेश्वरी गङ्गादेव्यै नमः। ॐ अहिरिव भोगैः व्रजेति बाहुञ्जाय हेतिं परिबाधमानः हस्तगणो विश्वाभ्ययुणानि विद्वान् पुमान् पुमाग्गुसं परिबाधुभ्यस्वदः सिन्धोरिव प्राध्वणे सुधना सोपा